तने पीड़ावत् तत्तिलाभे भोरेरा जातपूर्वं जगजमन्तः प्रजानान्तन्ये मनः शिवमङ्गलमस्तु नमोदरदा भक्तिस्तनिजातिरन्तरविदं प्रजासु दुःखमान्नादिते किञ्चन कर्म क्रियते तन्मे मनः शिवमङ्गलमस्तु ईनीमं भूतं भुवनं भविष्यद्वर्गृहीतममृतेन सर्वं मार्गेण जगस्ताय तन्मे मनः शिवमङ्गलमस्तु समित्रिचः सामजतो गोपीरमित्रपुष्टिकारतया भाविवाराः समेतुर्गो सर्वमोदं प्रजानान्तन्ये मनः शिवमङ्गलमस्तु क्षोभरस्वानि वदन्मनुव्यानेनि यते भूसुनिर्वाणिन इव प्रतिष्ठन् जलधिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु त्रयम्बकं ददामहे सुगन्धिं पुष्टिवर्धनम् अवारुगमिमबन्धनान् मृत्योर्मुक्षीयमामृतात् हरिमामासादरसेरिका पुरुषः सर्वाङ्गोलं भूर्व एवेदगो सर्वं जगभूतं दत्तवार्यं उभाभितमस्य साण सदन्नेनातिरोहति एतावानस्य महिमा योध्यायाः पुरुषः आरोग्यविजला भूतानि रेखादस्याभितं त्रिपादोर्व उदद्गुरुभा पादांशः भवद्गुणः तदा विवन्धग्रामसासनानदन अविरतो विराजयत विराजादिपुरुषः सदाभिराजिज्यतपसाद् भूमिमदपुरः प्रसमाजज्ञा सर्वहुतः सम्प्रीतं प्रियगदायं मावगोपासगरे भायज्ञानारण्यग्राम्या स्वदेत समाजज्ञा सर्वहुतरिचः भावानि जगणे झन्ता गुरुविजये प्रसान्तदुःखसमान्तदायता भस्मात्तसदा प्रजायन्त देहे शोभया दत्ता गावो हरिनिरे समात्तसमाज्जाता आयावया तं जगन्यं वाराहिणि ब्रह्मण्डरकञ्जातं व्रतः तेन देवा अयजन्तदाञ्जारिकयसदे जगोरुगं व्यदतो गतिधाप्यगलयन्नमुखं किमस्याशिप्तिं बाहो किवो बाधाहो जयते ब्राह्मणोऽस्यमुखमासे बाहो राजन्यः क्रीडा भूरो नादस्यादिपमस्यः पृथिव्याङ्गदोदर अजायता चन्द्रमा मनसो जातसगचो सूर्यो अजायता गोत्राद्वा ईश्वराणस्य मुखादिविराजायता नाभ्या आशीर्यं दर्गदतो श्रीनाथो समावर्तता पृथिव्यां भूमिदृश्यः गोत्रान् ददातो वा अगणमयान्नाथपुरुगानालिकादेवाजन्यमतन् वदन्तो व्यासीदायं ग्रीकमइदमः सरतभिः शब्दाध्यासन् पारिद्य स्पृहे नवदशामिदः कृताः देवाजन्यवन्तन्वान अवगवन् गुरुभं पशुं वाजगणेनन्यमयजन्त देवास्तानि धर्माणि प्रथमान्य षण्णातेहनाकं महिमानः स्वतन्त्रपूर्वे साभ्याः सन्ति देवाः अभ्यः सम्प्रीता पृथिव्ये रथा चतुर्भगार्मणः समावर्तनागरे तस्य पुष्टाभिधवद्रोपणे तन्मर्तस्य देवतपमाजनमग्रे भेदाः वेदपूर्वं महान्तम द्वितीयवर्णः
परस्ताता ताने मापिदितवान् विवृत्तमे तेनान्यः भन्ता विद्यते यानाय प्रजापतिश्चरति गवे अन्तरय यमाना बहुधा विजायते तस्यादो निम्बारि पश्यते धीरा सुसिन्धावन्तर्भवना